Good morning. We will read Sri Gayatri Bhujanga Stotram today morning. Ushakala gamyamudatta swarupam akara pravishtamudaranga bhusham ajesadi vandyamajarchanga bhajamanaupamya rupam bhajamyadi sandhyam सदा हंसयानां स्फुरद्रत्नवस्त्रां वराभीतिहस्तां खगाम्नायरूपां स्फुरत्साधिकामक्षमालाञ्च कुम्भं दधानामहं भावये पूर्वसन्ध्याम् प्रवाळप्रकृष्टाङ्गभूषोज्ज्वलन्तीं सकीटोल्लसद्रत्नराजप्रभातां विशालोरुभासां कुचाश्लेषहारां भजे बालकां ब्रह्मविद्यां विनोदाम् स्फुरच्चन्द्रकान्तां शरच्चन्द्रवक्त्रां महाचन्द्रकान्ताद्रिपीनस्थनाढ्याम् त्रिशूलाक्षहस्तां त्रिनेत्रस्य पत्नीं वृषारूढपादां भजे मध्यसन्ध्याम् षडाधाररूपां षडाधारगम्यां षडाध्वातिशुद्धां यजुर्वेदरूपां हिमाद्रेत्सुतां कुन्ददन्तावभासां महेशार्थदेहां भजे मध्यसन्ध्याम् सुषुम्नान्तरस्थां सुधासेव्यमानामुकारान्तरस्थां द्वितीयस्वरूपां सहस्रार्करश्मिप्रभासत्रिनेत्रां सदा यौवनाढ्यां भजे मध्यसन्ध्याम् सदा सामगानां प्रियां श्यामलाङ्गीम् अकारान्तरस्थां करोल्लासिचक्राम् गदा पद्महस्तां त्वनत्पाञ्चजन्यां खगेशोपविष्टां भजे मान्तसन्ध्याम् प्रगल्भस्वरूपां स्फुरत्कङ्कणाढ्याम् अहं लम्बमानस्थनप्रान्तहारां महानीलरत्नप्रभाकुण्डलाभ्यां स्फुरत्स्मेरवक्त्रां भजे तुर्यसन्ध्याम् सदा तत्त्वमस्यादिवाक्यैकगम्यां महामोक्षमार्गैकपाधेयरूपां महासिद्धविद्याधरैः सेव्यमानां भजेऽहं भवोत्तारणीं तुर्यसन्ध्याम् हृदम्भोजमध्ये परां नायमीडे सुखासीनः सद्राजहंसां मनोज्ञाम् सदा हेमभासां त्रयीविद्यमध्यां भजामस्तु वामो वदामस्मरामः सदा तत्पदैस्तूयमानां सवित्रीं वरेण्यां महाभर्गरूपां त्रिनेत्रां सदा देवदेवादिदेवस्य पत्नीं महान्धीमहीत्यादिपादैकजुष्टाम् अनाथं दरिद्रं दुराचारयुक्तं शठं स्थूलबुद्धिं परं धर्महीनं त्रिसन्ध्यं जपध्यानहीनं महेशीं परं चिन्तयामि प्रसीद त्वमेव। इतीदं भुजंगं पठेद्यस्तु भक्त्या समादाय चित्ते सदा श्रीभवानीं त्रिसन्ध्यस्वरूपां त्रिलोकैकवन्द्यां समुक्तो भवेत् सर्वपापैरजस्रम्. So this Gayatri Bhujangam has 12 slokas. It gives the Adi Sankhya for first 2 slokas or 3 slokas, then Madhya Sandhya for about 3 slokas, 3 or 4 slokas, then Anta Sankhya for 1 sloka, then Turya Sankhya for 2 slokas, then in general the Sada Tatpadai
स्तूयमानां सवित्रीं सदा तत्पदै स्तूयमानां सवित्रीं वरेण्यं महाभर्गरूपां त्रिनेत्रां सदा देवदेवादिदेवस्य पत्नीं महान् धीमहीत्यादिपादैकजुष्टां. So gives the complete meaning of all the three sandhyas together. And Falasruti itidam bhujangam phatet yastu bhaktya samadaya chitte with a peaceful mind, samadaya chitte sada sri bhavanim trisandhya swarupam trilokaikavandyam samukto bhavet sarva papairajasram, which frees from all sins, sarva papa ajasram. In the morning, Gayatri Bhujangam, with Gayatri Bhujangam, good morning. One and all, Swasti.